ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 24 श्लोका 8। ततः शङ्का आविष्टः सः पुनः। ततः शङ्का आविष्टः सः पुनः। ततः शङ्काविष्टः स पुनः। ततः शङ्काविष्टः स पुनः। अतिदुष्टः अस्य जनकः। अतिदुष्टः अस्य जनकः। अतिदुष्टोऽस्य जनकः। अतिदुष्टोऽस्य जनकः। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। गुरु उक्त्या गुरु उक्त्या गुरूक्त्या गुरूक्त्या तत् गेहे किल तत् गेहे किल वरुणपाशैः वरुणपाशैः तम् अरुणत् तम् अरुणत् तमरुणत् तमरुणत् वरुणपाशैस्तमरुणत् वरुणपाशैस्तमरुणत्। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। गुरोः च असान्निध्ये असान्निध्ये गुरोश्च सान्निध्ये गुरोश्चासान्निध्ये गुरोश्चासान्निध्ये स पुनः अनुगान् दैत्यतनयान् अनुगान् दैत्यतनयान्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। भवद्भक्तेः तत्त्वं भवद्भक्तेः तत्त्वं भवद्भक्तेस्तत्त्वं भवद्भक्तेस्तत्त्वं परमम् अपि विज्ञानम् अशिषत् विज्ञानमशिषत्। भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। भवद्भक्तेस्तत्त्वं परममपि विज्ञानमिषषत्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः। गुरूक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान्। भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः।
गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्